श्रीसूर्याष्टोत्तरशतनामस्तोत्रम्। श्रीगणेशाय नमः। वैशम्पायन उवाच। शृणुष्वा राजन् शुचिर्भूत्वा समाहितः। क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितम्। धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते। सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गभस्ति मानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः। वैद्युतो जाटरश्चाग्निरैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पक्षामासा ऋतुस्तथा। संवत्सरकरोश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोंशुश्च जीमुतो जीवनोरिह। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वशादिरलोलुपः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता। मनः सुपर्णो भूतादिः शीघ्रः प्राणधारणः तन्वन्तरीर्धूमकेतुरादिदेवोदितेः सुतः। द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम्। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः नाम्नामष्टशतं पुण्यं शक्रेणोक्तं महात्मना। शक्राच्च नारदः प्राप्तो दौम्यश्च तदनन्तरं दौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामानवाप्तवान्। सुरपितृगणयक्षसेवितं ह्यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं त्वमपि मनश्चपि देहि भास्करम्। सूर्योदये यस्तु समाहितः पठेत्स पुत्रलाभं धनरत्नसञ्चयान् लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पराम्। इमं स्तवं देववर्षयो नरः प्रकीर्तयोच्च च सुमनाः समाहितः विमुच्यते शोकदवाग्निसागराल्लभेत कामान् मनसा यथेप्सितान्। इति श्रीमहाभारते युधिष्ठिरधौम्यसंवादे आरण्यकपर्वणि श्रीसूर्याष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।